मदाचार्य गुरुपरम्परां सुप्रभातं सर्वेभ्यः नमस्कारः। अस्माकम् अद्यतनविषयः संस्कृतत्वं शब्दपरिष्कारः च। प्रतिदिनमपि एषः विषयः प्रवर्तते। यः कोऽपि अस्मासु आचार्यः संसाधकः अनुदिनमपि सत्रद्वयम् एकं वा सत्रं स्वीकरोति अस्मिन् विषये। आरम्भे चिन्तयामः चेत् कश्चन ग्राफ् अस्माभिः दृश्यते। किमपि विवरणं पश्यामः। सामान्यरूपेण तत् भवतां परीक्षणदृष्ट्या नास्ति, अस्माकमपि और पूर्णरूपेण सटीक् नास्ति, तथापि अनुमानितं किमपि अस्ति। भारते यदि विद्यालयानां संकल्पना अथवा अनुमानं चिन्तयामः चेत् कति विद्यालयाः स्युः? विद्यालयः संस्कृतस्य न विद्यालयः अर्थात् स्कूल्, संस्कृतमहाविद्यालयः न विद्यालयः इति अभिप्रायः। स्कूल् सर्वमपि कति स्युः अनुमानेन? 1000, 2000, 3000 लक्ष स्युः। तर्हि 15 लक्षं विद्यालयः अनुमानितः। इतोपि 5.5 अपि भवितुमर्हति। प्रतिदिनमपि उत्पद्यन्ते विलीयन्ते च संसारस्य स्वभावः, अतः सा स्थितिः अपि अस्ति। तथापि अनुमानितं वयं चिन्तयामः एतदेव सम्यक् इति। एकधिकम् एकन्यूनमपि भवितुमर्हति। इतोपि पश्यामः चेत् भारते महाविद्यालयाः कति स्युः? अत्रापि संस्कृतमहाविद्यालयः न, सामान्य सर्वेपि महाविद्यालयाः, संस्कृत अपि और मॉडर्न अन्य। अनुमानेन कति स्युः? यतोहि यदर्थं वयम् अत्र उपस्थिताः, यत् कार्यं कर्तुं संस्कृतक्षेत्रे वयम् अत्र कार्यशालादृष्ट्या समवेताः, तस्य किमपि सम्बन्धः यथा भवति अथवा एतादृशमपि किमपि अवलोकनीयं भवति, तेनपि किमपि अस्माकं कार्ये काचित् प्रेरणा भवितुमर्हति। अतः सामान्यरूपेण चिन्तयामः तर्हि 50,000 50,000 के सन्ति महाविद्यालयाः, कालेज्। पुनः पश्यामः चेत् भारते तकनीकी प्रोफेशनल् महाविद्यालयाः अपि सन्ति, अन्यपि सन्ति, किन्तु तादृश अन्यत् मैनेजमेंट इतोपि अन्यत् अपि। एते कति स्युः? 10,000 अर्थात् 1400 एतादृशसंस्थाः सन्ति। 10,000 तु अधिकमस्ति। अन्येषु तत्र गणना नास्ति, किन्तु एतद् विशिष्य अस्माकं तकनीकी प्राविधिकक्षेत्रे सन्दर्भे चिन्तयामः चेत् अन्यः एकः कश्चन विषयः, भारते विद्यालयछात्राः कति स्युः? यदि भारते विद्यालयाः 15 लक्षं तर्हि छात्राः कति स्युः? यतोहि संस्कृतस्य सम्बन्धः तत्रापि अस्ति। ते जानन्ति, पठन्ति, अनुवादं कर्तुं शक्नुवन्ति न वा, तथापि संस्कृतेन अस्माकं धारया तेषामपि युक्तता अस्ति। अतः ते कति स्युः आदि अनुमानेन कियत् कर्तुं शक्यते? 15 लाख इंटू एवरेज 25 कोटि 25 एवं चिन्तयामः। पुनः भारते विद्यालयेषु अध्यापकाः कति स्युः? यदि 25 कोटि छात्राः सन्ति, 15 लक्षं भारते विद्यालयाः सन्ति, तर्हि भारते विद्यालयेषु अध्यापकाः कति स्युः? अध्यापितारः अनुपातः वयं चिन्तयामः, तदपि कोटि अथवा कति स्युः चेत् 1 कोटि सामान्येन। स्वागतम्। पुनः एकम् इतोपि अन्तिमं, भारते महाविद्यालयछात्राः कति स्युः? विद्यालयछात्राः 25 कोटिः, भारते विद्यालयेषु अध्यापकाः 1 कोटि, तर्हि भारते महाविद्यालयछात्राः एते कति स्युः? 50,000 महाविद्यालयेषु अथवा प्रोफेशनल इत्यादि तकनीकी विद्यालयेषु एतदपि परिगणयामः चेत् 51400 एवं भवति 51,000। 1 कोटि स्युः 4 कोटि चतुष्टयम् अथवा 4 कोटि छात्राः महाविद्यालयछात्राः। सम्यक्। इतोपि संस्कृतक्षेत्रं प्रति आगच्छामः चेत् भारते संस्कृतशिक्षकाः 1 लाख स्युः, 1,02,000, 30 लक्ष यदि शिक्षकाः विद्यालयस्तरे सन्ति, तर्हि तेषु 30 लक्ष शिक्षकेषु संस्कृतशिक्षकाः कति सन्ति? 2 लक्ष। अधुना अस्माकं किञ्चित् ऊहापोहः भवति, ग्राफ् नतोन्नतं भवति। अतः अग्रे पश्यामः, भारते संस्कृतविश्वविद्यालयः कति स्युः?
कति सन्ति? अत्र तु बहु नास्ति। 16 सन्ति, 17 सन्ति, 17 संस्कृतविश्वविद्यालयाः सन्ति। पश्चात् भारते संस्कृतविश्वविद्यालये प्राध्यापकाः कति सन्ति? संस्कृतविश्वविद्यालय अर्थात् केन्द्रीय संस्कृतविश्वविद्यालय, राष्ट्रीय संस्कृत विश्वविद्यालय तिरुपति अथवा लाल बहादुर शास्त्री एवं वाल्मीकि इत्यादि इत्यादि सर्वेपि भवन्ति आहत्य कति स्युः अध्यापकाः वयं? प्रमोद भुटोलिया महोदय सदृशाः अथवा अनूप पाण्डे महोदय सदृशाः अस्माकं गणना अङ्गुलिगण्यः अस्माकं तत्र का यथा तर्हि कति स्युः? 1400 कति सन्ति विश्वविद्यालयस्तरे संस्कृतविश्वविद्यालयेषु अध्यापकाः प्राध्यापकाः एतावन्तः सन्ति। अस्माकं ग्राफः 2 लाख अस्माकं संस्कृतशिक्षकाः सन्ति विद्यालयस्तरे, तत्र अस्माकम् अधिकमस्ति। संस्कृतविश्वविद्यालयेषु वयं कति स्मः? 1400 संस्कृतविश्वविद्यालयाः आहत्य 17 सम्यक्। तदा इतोपि पश्यामः भारतस्य जनसङ्ख्या कियती अस्ति? 2014 नो नरेन्द्र मोदी महोदय कदारभ्य अस्ति? तदारभ्य प्रतिदिनमपि सः सामान्यज्ञानप्रश्नं प्रतिदिनमपि प्रतिभाषणमपि वदति 125 करोड़ 125 इतने। तर्हि एतस्य अनुमानेन पठितुं तु शक्यते खलु नहीं? तो सामान्येन एतदस्ति 24 2024 गणनानुसारम् इतोपि अधुना तु वयं 25 अस्मिन् स्मः 2025। एतावती संख्या अस्माकं भारतस्य भारतदेशस्य एव और वैश्विक स्तरे विश्वभाषा संस्कृतं वसुदेव कुटुम्बकम् इत्यादि अवधारणा अस्माकं भारतीय ज्ञानप्रणाल्यां सन्ति। ततः पश्यामः चेत् अस्माकं एतेषु संस्कृतस्य ज्ञातारः अथवा अध्येतारः च कति? ज्ञातारः अर्थात् शास्त्रादिकं जानन्ति, अध्येतारः अर्थात् ते शास्त्रं जानन्ति न वा किन्तु भाषापरिचयः विद्यालयेषु 30 लाख छात्राः यदि सन्ति तेषां सर्वेषामपि सम्बन्धः संस्कृतेन अस्ति। अतः संस्कृतस्य ज्ञातारः अथवा अध्येतारः कति स्युः? 50 ते सर्वेपि सन्ति। यदि स्वल्पः सन्ति खलु तथापि संख्या अस्माकं महाविद्यालयसंख्या विश्वविद्यालयसंख्या पश्चात् विद्यालयानां संख्या संस्कृताध्यापकानां संख्या छात्राणां संख्या एतत् सर्वमपि अस्ति, तत्र न्यूनाः सन्ति। अन्यविषयस्य अपि अधिकाः सन्ति किन्तु संस्कृतस्य संख्या तत्रापि अमूल्यगण्या। पॉइंट मध्ये तद्दिने अपि चर्चा आसीत् प्रायः यत् एवम् आगच्छति अनुमानं। तर्हि एतावन्तः वयं किं वा कुर्यामः अथवा अस्माकं पार्श्वे यदि एवम् अस्ति तर्हि किं वा भवेत्? तदा अस्माभिः संस्कृतेन अनुवादः करणीयः अर्थात् सः अधिकः भवति अनुपातः अर्थात् तत्र यदि 100 सन्ति चेत् संस्कृतजनाः 2 शतसु संख्या 2 अथवा अधिकाधिक संख्यात्रयम् एवं परसेण्टेज् अनुपातः। तर्हि अस्माकं 97 98 अथवा 96% अस्माकम् अवशिष्टं भवति। तेषां कृते करणीयम् अस्माभिः कार्यं। किं करणीयम्? एतादृशम् अनुवादकार्यम्। अतः वदामः खलु वयं यत् सरलभाषया लेखनीयं। किमर्थं लेखनीयम्? एतेषां कृते लेखनीयं। केषां कृते? 97%। मम लिखितः ग्रन्थः अथवा भवद्भिः लिखितः ग्रन्थः अविराज राजेन्द्र महोदयाय पर्याप्तः न भवति नहीं? अथवा अन्य अपि विद्वांसः अस्माकं कुलपतयः सन्ति अथवा शास्त्रविद्वांसः ब्रजभूषण ओझा महोदयः सन्ति, इतोपि अन्य अनेके सन्ति। तो तेषां कृते मम लिखितः ग्रन्थः तो जाड्याय भवति। मम भाष्यस्तरः अथवा भवतां भाष्यस्तरः अहमपि भवत्सु एव अस्माकं सर्वेषामपि भाष्यस्तरः तेषां कृते तो पर्याप्तः न भवति। तर्हि केषां कृते भवति? यत् पठितं तद् गुरुवे समर्पितम् अथवा स्वयं लिखितं स्वस्य लेखं स्वयं पठामः किम्? तेषां कृते अस्ति अस्माकं कार्यं। केषां कृते? विदुषां कार्यम् अस्माकं कृते प्रेरणायै सौकर्याय भवितुमर्हति किन्तु सरलभाषया सरलसंस्कृतेन सरलमानकमाध्यमेन लेखनम् अस्माकं केषां कृते अस्ति? 97% जनानां कृते। सम्यक्। 100 छात्रेषु यदि प्रतिशतत्रयमपि अस्माकं संस्कृतजनाः सन्ति तर्हि 97% जनाः तेषां कृते किमस्ति? आर् यु स्टिल्? अत्र प्रश्नस्य नास्ति, तत्र किञ्चित् तत्र करणीयं, क्लिक् करणीयम्। आर् यु स्टिल् देयर्? तत्र कश्चन अन्यः चिन्ता नास्ति। अतः सरलभाषया अस्माभिः यद् लेखनीयं तत् केषां कृते लेखनीयं? तेषां कृते लेखनीयम्। अर्थात् विदुषाम् आश्रये यदि वयं स्मः तर्हि तेषां कृते
न्यूनाः स्मः वयं, किन्तु अस्माकम् आश्रये ये सन्ति ते तु अनेके सन्ति, कोटिशः लक्षशः जनाः सन्ति। अतः अस्माभिः यत् कार्यं करिष्यते तद् एतदर्थं प्रेरणात्मकम् अस्ति, यतः अस्माकं पृष्ठतः अस्माभिः लिखितं ग्रन्थम् अथवा अस्माकं लेखस्य पठितारः अथवा सरलमानकसंस्कृतेन वयं यद् लिखामः तस्य पठितारः अनेके सन्ति। वयं सर्वदा अपि पुस्तकालयं प्रति गच्छामः, जम्मू परिसरे अनेकानि पुस्तकानि सन्ति, बिल्डिंग परिसर अट्टद्वयमस्ति, ये फ्लोर् अपि उपरि अपि सर्वत्रापि धूलिः भवति। एकवारं रौण्ड् अपि करोति चेत् कासः भवति और एतद् भवति, धूलिः तत्र अस्ति। पश्यामः खलु पुरातनं ऋग्वेदं ददातु, ऋग्वेदं पुस्तकालयं गत्वा अन्विषामि चेत् तद् ज्ञानं तु अनन्तरम् आगच्छति, ततः पूर्वं स्वास्थ्यं प्रभावितं भवति। यद्यपि आयुर्वेदस्य भाषा योगस्य मूलम् आयुर्वेदः, आयुर्वेदस्य मूलं संस्कृतं, तथापि तस्य संस्कृतस्य अपेक्षया स्वास्थ्यं प्रभावितं भवति। किमर्थं? तद् सः ग्रन्थः न जाने 5 वर्षेभ्यः अथवा 50 वर्षेभ्यः उद्घाटितः नास्ति। तस्मात् तत्सर्वमपि उद्घाटनीयं, तत्र पर्यन्तमपि गन्तव्यं। ते सर्वे अपि 97% जनाः ये सन्ति ते सर्वे अपि तान् ग्रन्थान् प्रति पठितुम् आगच्छेयुः। तेषां सर्वेषामपि प्रेरकाः वयमेव स्मः। अस्माकम् एव लेखनेन, अस्माकमेव सरलसंस्कृतेन सम्भाषणेन एव ते संस्कृतं प्रति युक्ताः भविष्यन्ति, पश्चात् मुख्यधारां प्रति आगच्छन्ति, ततः ते शास्त्रं प्रति। अस्माकमपि उद्देश्यम् एतदेव, सामान्या सम्भाषणात् वाङ्मयपर्यन्तं, वाङ्मयं प्रति एतदेव उद्देश्यं चेत् ते अनया रीत्या आगच्छन्ति। अतः अस्माभिः यत् कार्यं क्रियमाणमस्ति तत्र अस्माभिः जागरूकता सम्पादनीया। संस्कृतस्य अवनति या ह्रास जितना होना था वो हो चुका। इसके बाद संस्कृत ऊपर ही जाएगी, नीचे नहीं जाएगी। सा विद्याया विमुक्तये तस्य सूत्रमेवेतद् कि शिक्षायाः उद्देश्यमेवेतद् कि शास्त्रं पठति स उपरि, तत्र गन्तुम् उपरि न वदामि अहं। मम कथनस्य अभिप्रायः यद् इतः परं मम नाम सत्यदेवः, अत्र शुद्धमपि भवति मम नाम सत्यदेवः, तर्हि ह्रासः न भवति संस्कृतस्य। अरे अरे संस्कृतजनाः अथवा संस्कृत सम्भाषणशीलाः ये सन्ति अथवा संस्कृतभारतीजनाः, भवन्तः तो द्विवचनम् अथवा मध्यमपुरुषमेव त्यक्तवन्तः, तर्हि तस्य किम् उत्तरं भवेत्? तदा किम् अस्माभिः स्वस्य पादः पृष्ठतः अपसारणीयः? नहि, अस्माभिः उत्तरं दातव्यं, तथापि विनम्रतया। विनम्रतया अर्थात् अहम् एतत् जानामि चेत् एतदेव तावत् नास्ति। शास्त्रं यावत् अन्तः वयं पत्राणि उद्घाटयामः तर्हि तावदेव गाम्भीर्यं, विनम्रता अस्मासु आगच्छति। किमर्थं? शास्त्रस्य अपारता अस्ति। अतः तेषाम् उत्तरम् अस्माभिः नमस्कारं कृत्वा, साष्टाङ्ग प्रणामं कृत्वा, यावत् अपि घमण्डी उपरि उपरि भवति तावत् अपि पुरतः यः जनः भवति सः लघु भवति, ब्रह्मराक्षसः भवति। रेडियो मध्ये आगच्छति खलु कथा, एकः क्रोधं करोति चेत् द्वितीयः हसति, हसति चेत् हसति तदा राक्षसः अपि न्यूनः जायते। अर्थात् आकारेण लघुकायः जायते। एवं हसन्नेव सः नष्टः भवति। अतः समाजे अपि एतादृशी स्थितिः यदि अस्ति, केचन तादृशाः जनाः सन्ति, तेषाम् उत्तरम् अस्माभिः एवं रीत्या एव दातव्यं यत् वयं तो, अतः केनचित् उत्तरम् उक्तं यत् महोदय वयं तो द्विवचनं त्यक्तवन्तः, मध्यमपुरुषं त्यक्तवन्तः, भवन्तः तो सर्वमपि त्यक्तवन्तः, वचनत्रयमपि त्यक्तवन्तः, अर्थात् किमपि एकमपि वाक्यं न वदन्ति, मध्यमपुरुषं विहाय अपि न वदन्ति। अतः सा स्थितिः ते वदन्ति एवं रीत्या। अतः तेषाम् उत्तरम् अस्माभिः एवं रीत्या अपि दातुं शक्यते। अतः अस्माभिः यत् कार्यं करणीयमस्ति, अस्माकम् अनुवादकार्यं यदस्ति तस्मिन् अनुवादकार्ये सरलत्वं तु भवेत्, किन्तु संस्कृतत्वम् अवश्यं भवेत्। संस्कृतत्वम् इति कथनस्य अभिप्रायः यत् सरलं तु कुर्मः, किन्तु सरलम् एवं कुर्मः यत् कालान्तरे तेन ह्रासः भवेत्। अतः अस्माभिः सरलता सम्पादनाय सरलभाषया एव अनुवादः करणीयः, सम्भाषणं च करणीयं। सर्वमपि आङ्ग्लभाषामपि, आङ्ग्लजनाः, इङ्ग्लेण्ड् जनाः अत्र आगच्छन्ति, भारतजनाः, भारते ये इङ्ग्लिश् जानाति सः तैः सह सम्भाषणं करोति चेत् वयं न अवगन्तुं शक्नुमः। सः अपि न अवगच्छति अस्माकम् इङ्ग्लिश्, किं वदति सः अपि किम् उक्तम्, एवं तस्य बोधं कारयितुमपि अस्माभिः प्रकारान्तरेण कथनीयं भवति। यतोहि तस्य दैनिकभाषा सा रीति पद्धति, तर्हि भाषान्तरेण अस्माकं लेखनम्, अस्माकं स्तरः अन्तः बहु किमपि भवितुमर्हति, अस्माकं ज्ञानं पर्याप्तं भवितुमर्हति, किन्तु लोककल्याणाय, समाजकल्याणाय अस्माभिः सरलरीत्या सम्पादनीयं। सरलरीत्या सम्पादनीयं चेत्
किं करणीयं सरलभाषायै अस्माभिः संस्कृतत्वं तत्र शब्दपरिष्कारः च आवश्यकः। सः शब्दपरिष्कारः अथवा संस्कृतत्वं सम्पादनीयं चेत् कथं वयं कर्तुं शक्नुमः? शब्दपरिष्कारसन्दर्भे अस्माकं चर्चा प्रतिदिनं भवति एव। संस्कृतत्वं किं तर्हि किमस्ति लिखितम्? एकवारं पठामः वयं किमस्ति? अस्माकम् अनुवादकार्ये एतादृशानां पदानां प्रयोगः भवति। अव्ययपदानि सन्ति वा किमपि, किन्तु वयम् एवं कुर्मः। तर्हि किमस्ति? एवम्, अपि च पुनः एवं च, तथा च, एवं, अपि च, पश्चात् अथ च, किन्तु, नाम, अर्थात्। किमस्ति एतत् सर्वमपि यत् उपस्थापितम्? अव्ययपदानि सन्ति, किन्तु अस्माकं सरलसंस्कृते एतेषाम् उपयोगः बाहुल्येन भवति। अतः अस्माभिः किं करणीयम्? एतत् सर्वमपि आरम्भिकस्तरे सम्यक् अस्ति। मम नाम अथवा किमपि हि अत्रापि विसर्गयोजनेन तदापि वयं प्रोत्साहनमेव कुर्मः। सम्यक् अस्ति, वदतु। आरम्भे दोषः भवति चेत् तदा परिष्कारं कर्तुं शक्नुमः। दोषमेव न करोति, मुखं न उद्घाटयति चेत् वक्तुं न शक्यते। वयं चिन्तयामः मौनं स्वीकृतिलक्षणम्, अथवा जानाति वा न जानाति, द्वयोः अपि मौनं सम्यक् एव। तर्हि एतद् शनैः अस्माभिः अनुवादसमये आरम्भे एवं प्रवर्तितुं शक्यते, सम्भाषणे अपि कर्तुं शक्यते, किन्तु कालान्तरेण अस्माभिः प्राथमिकस्तरात् परमप्राथमिकस्तरात् अल्पप्रगतस्तर पुनः प्रगतस्तरपर्यन्तं गन्तव्यम्। अतः अनुवादकाले एषा शैली अस्माभिः वारणीया लेखनसमये। किन्तु, परन्तु, च, तथा च, एवं च, अर्थात् एतादृशं वयं स्वस्य अनुवादकार्यात् वारयामः शनैः। तस्य विकल्पं वयं पश्यामः, किं प्रकारान्तरेण किं भवितुमर्हति, एतस्मिन् स्थाने कथं लिख्येत चेत् सौकर्याय भवेत्, अस्माकं ग्रन्थस्य अपि अस्माकम् अनुवादकार्यस्य अपि किञ्चित् तत्रापि सौष्ठवम् आगच्छेत्। अतः एषा शैली अस्माभिः वारणीया। एतानि एव पदानि सन्ति, एतदतिरिच्य सर्वम् अस्ति, तत् सर्वमपि न। एतादृशं येन अस्माकं गौरवम् अथवा अस्माकं शैली दुर्बला भवति, यैः अथवा येषां पदानां प्रयोगेण तत्सर्वमपि अस्माभिः परिहरणीयं स्वस्य अनुवादकार्यात्। अहं तो बहु कृतवान् गद्दिवसे, अद्य किं करोमि तदेव न। अद्य गद्दिने यत् जातं सम्यक्, तस्य आधारेण वयम् अद्य वदन्तः स्मः। अद्य अनेन आधारेण यद् भविष्यति, श्वः तथा अग्रे किं करणीयमिति सन्दर्भे वयं पश्यामः, चिन्तयामः। अतः किं करणीयं? संस्कृतत्वम् आनेतव्यं। संस्कृतत्वम् आनेतव्यं चेत् किं वाक्यमस्ति? एकवारं पठामः। रामः लक्ष्मणः सीता च वनं गच्छति और गच्छन्ति। द्वयमपि शुद्धं किम्? शुद्धमस्ति? शुद्धमस्ति। सम्यक्। तर्हि किं कर्तुं शक्यते? किमपि कर्तुं शक्यते? कर्तुं शक्यते? नहीं कर्तुं शक्यते। समासः किम्? हाँ, समासः तो न करणीयः। समासकरणे तो अस्माकं कादम्बरी लेखितुं तो वयं श्वः एव सिद्धः, अथवा अद्यैव 1 घण्टानन्तरं लिखामः। किन्तु यत् कादम्बरी सर्वे अपि जानीयुः तत्र किं लिखितमस्ति, अतः तद् कार्यं करणीयं। पुनः पुनः समासविस्मृतिः करणीया। अतः द्वयमपि शुद्धं। भवतां कथनं योग्यं, बहु सम्यक्। द्वयमपि शुद्धं चेत् उभयतः अपि कर्तुं शक्यते, किन्तु प्रामाणिकता। समाजः पृच्छति खलु, वैयाकरणादि अत्र भवन्ति, ते पीडयन्ति कथं? सर्वे पृच्छन्ति, उदाहरणं ददातु, प्रामाणिकं किम्, एकं वदतु एग्जाम्पल्। तदा एग्जाम्पल् किम्? एतादृशमपि प्रमाणदृष्ट्या अपि समाजस्य उत्तरं दातव्यं, कार्यं करणीयं। कार्यं न करणीयं चेत् अद्यत्वे यः कोलाहलमधिकं करोति तस्य प्रभावः भवति। सः सम्यक् वदति वा सम्यक् वदति, दूषयति वा प्रशंसयति, किन्तु प्रभावः तस्य भवति। यः मौनं भवति, जनाः चिन्तयन्ति तस्य दोषः स्यात् कदाचित्, अतः सः शृण्वन् अस्ति। अतः किमपि उत्तरं, कश्चन परिहारः तु वक्तव्यः। अतः आदित्य अत्र किं लिखितं? कः श्लोकः? नरस्य वृत्तम्। अतः कुत्र प्रयोगः अस्ति, अस्ति वा नास्ति, भवितुं शक्नोति वा न, अतः तत्सर्वमपि अस्माभिः प्राप्यते। अतः अन्वयः अस्ति एवम्। अत्रापि अर्थं पश्यामः चेत् एवमस्ति। पञ्चतन्त्रे उल्लिखितम् एतत् पद्यं। तत्र मनुष्यस्य चरित्रं सूर्यः चन्द्रः वायुः अग्निः आकाशः पृथ्वी मनः यमः दिनं रात्रि च उभे सन्ध्ये धर्मः प्रातःकालीन संध्या सायंकालीन धर्मः च जानाति। अर्थात् मनुष्यस्य चरित्रं या धर्म
किसको जानता है या धर्मम कह जानाति, तो फिर धर्मम अर्थात अस्माकं स्वभावः अस्माकं कृत्यं यद् अस्माभिः करणीयम्। सम्यक् चित्रं ये स्वीकुर्वन्ति ते श्वः निमित्तमपि मेमोरि स्थापयन्तु। श्वः कार्यशाला अपराह्णे समाप्ता भवति। तदा अजमेरगढ़, फैजागढ़, तेजागढ़, लेजागढ़ एतत् सर्वमपि जयपुरे अस्ति। तत्र गत्वा चित्रं स्वीकरणीयं स्यात्। मेमोरि फुल् भविष्यति चेत् अस्माकं स्वभावः, अन्य आचार्य अस्माकम् उक्तवन्तः, वयम् अहम् एतस्मिन् पक्षे नास्मि। सम्यक् यत् चित्रं स्वीकरणीयं। चित्रस्वीकरणस्य किं भवति, वयमपि गच्छामः। श्वः किला द्रष्टुं गच्छामः सायङ्काले। तत्र इतिहासः कः लिखितः, कः आसीत्, कः संघर्षं कृतवान्, 10-12 पराजयं प्राप्य कः जयं प्राप्तवान्, तत्सर्वं पठितुं मम पार्श्वे अवसरः नास्ति। सेल्फी तो स्वीकरणीयम्। अहं तत्र गतवान्, यतोहि तत्क्षणमेव अथवा सायङ्काले फेस्बुक् मध्ये स्थापनीयं। फेस्बुक् मध्ये स्थापनीयं तर्हि तच्चित्रं तो भवेत्। अहम् अनुवादकार्यं किं कृतवान्, तत्र अन्येषां पदानाम् अथवा प्रकारान्तरेण पदानां प्रयोगं कृतवान्, तत्सर्वं कः पश्यति। तत्तु अहं दर्शितुं न शक्नोमि, यतोहि तत्र तो बहवः अशुद्धाः सन्ति। अतः चित्रं तो स्थापनीयं। किला मध्ये गतवान्, तदा किं करोमि, मेमोरि फुल् भवति। मध्याह्ने 1 घण्टानन्तरं तो किं डिलीट् करोमि, अतः अस्तु कार्यशालायाः एतत् डिलीट् करोमि, एतत् तो स्थापयामि। तर्हि एतत् सर्वमपि कालान्तरे गच्छति। अद्य समयः पठितुं नास्ति, लेखितुं नास्ति, अतः लेखनीयम् अधिकाधिकं। सम्यक् 10 वारं लेखनीयं। संस्कृतं गीतां जीवने आजीवनं पठतु। एकमपि दिनं न त्यजतु जीवने। 70 साल जीवति अथवा 100 वर्षाणि यावत् जीवति, 100 × 365 करोतु, यावन्ति दिनानि भवन्ति, प्रतिदिनं पठतु। प्रतिदिनमपि नूतनमेव अवगम्यते। प्रथमपर्याये पठति, प्रथमम् अध्यायं किमपि संज्ञानं भवति। द्वितीयपर्याये यदा पठति, एतत् स्तरः अपि वदति, परिवर्तितः भवति, प्रकारान्तरेण अधिगम्यते। यावत् पर्यायमपि पठति, सर्वस्य समाधानम् एकः अपि श्लोकः भवितुमर्हति, एकः शब्दः सम्यक् ज्ञातः। अतः अस्माभिः एवं रीत्या लेखनकार्यमधिकं करणीयम्। अत्र चित्रस्वीकरणम् एतत् सर्वं योग्यं न। पीपीटी ददातु अथवा एतत् ददातु, पीपीटी न ददाति, कञ्जूस् अस्ति, एवं चिन्तयन्तः स्युः, किन्तु योग्यं न। लेखनीयं यावत् शक्यं, तदनन्तरं दीयते, किन्तु न लप्स्यते। यदि न लब्धं तर्हि पञ्चव्यञ्जनानि होटेल् मध्ये सन्ति, रसगुल्ला प्रतिदिनं प्राप्यते, प्रातः अपि अल्पाहारे बहु किमपि प्राप्यते, तस्य सर्वस्य ऋणार्पणं कदा भवेत्। अतः लेखनीयं, लेखनेन अभ्यासः। तो अत्र अन्ये एकः एव चकारः सम्यक् वा, तदेवं प्राप्तिश्च उभे संज्ञे धर्मश्च धर्मः च इत्यत्र एकमपि पर्याप्तं। द्वयं स्थापनीयम्, अर्थात् द्वयं न अधिकं न स्थापनीयं। तच्च च बहु करोति, किन्तु बहु क्रियते चेत् अस्माकं गौरवं गच्छति। किन्तु दोषः भवितुमर्हति। अत्र सम्यक् एव, तद् भवन्तः मम अपेक्षया अधिकं जानन्ति, वैयाकरणाः सन्ति, किन्तु तत्र अधिकं मम अभिप्रायः एवमस्ति, श्लोके यावन्तः चकाराः दत्ताः सन्ति, ते तत्र अन्वये अपि द्रष्टव्यः न वा? अन्वये तु द्रष्टव्यं। अन्वयार्थे तत्र अन्वयार्थे तत्र द्रष्टव्यं। किन्तु तदर्थम् अहं न लिखितं। मम प्रयोजनम् एतस्य स्थापनस्य, यत् सीता, रामः लक्ष्मणः सीता च वनं गच्छति अथवा गच्छन्ति, द्वयमपि। अत्र गच्छन्ति अपि भवितुमर्हति, अनेकानि पदानि सन्ति। गच्छति अपि भवितुमर्हति, चकार प्रतिपदमपि चकार इत्यनेन अन्वयः क्रियते चेत् तथा अपि शक्यते। किन्तु न एवमेव भवति, एवं न भवति इति तर्कः न। तर्कः अस्माकम् अनुवादकार्ये अपि अथवा ज्ञानक्षेत्रे अपि बहु दूरं न नयति। कालान्तरे विवादः तत् प्रवर्तते, पश्चात् प्राप्यते किमपि न, गौरवमपि गच्छति। तस्मात् अन्वयार्थे चकाराः द्विवारम् आगताः, तस्य आवश्यकता नास्ति इति भवतः। आवश्यकता अस्ति वा एकेनैव सर्वेपि शब्दाः तत्र अनिलः अनलः द्वौ भूमि एते सर्वे केचन बहुवचनान्ताः द्विवचनान्ताः एते सर्वेपि सन्ति। अहं डिलीट् अपि कृतवान् तथा, यतोहि अहं सम्यक् लिखितवान्, तदा ततः न आगच्छति प्रश्नः। यत् सर्वमपि सम्यक् कृतवान् वा तदेव ब्रह्मवाक्यं न। भवन्तः अपि स्वबुद्ध्या अवगन्तुं शक्नुवन्ति किम्, अथवा यद् दीयते तद् लीयते, स्वीक्रियते, तथा न। सम्यक् अस्ति तेषां प्रश्नः। अहम् अपि ज्ञात्वा तत्र डिलीट् कृतवान्, कुत्र आसीत् कुत्र न आसीत्, किन्तु सम्यक् समीचीनं। येषां ज्ञानम् अस्ति सम्यक्, येषां नास्ति ते तत्रापि अस्माभिः मतीकरणीयः। अतः अस्माभिः किं करणीयं, संस्कृतत्वं यदि रक्षणीयं तर्हि शिष्टप्रयोगः, एतादृशः यथा एतेषां प्रश्नाः सन्ति, शिष्टप्रयोगार्थं किं करणीयं। किन्तु परन्तु एवं च इत्यादि सर्वमपि वारणीयं चेत् कार्यं किं करणीयं,
ग्रन्थः द्रष्टव्यः, कुत्र अहं दृष्टवान् कुत्र न दृष्टवान्। सम्यक्। एकः महोदय तस्मिन् दिने उक्तवान् यत् राष्ट्रं न महोदय राष्ट्रः अपि भवति। सम्यक् अस्ति, सम्यक् अस्ति वा नास्ति इति। चञ्चू वयं उकारान्त दीर्घ उकारान्त अपि आसीत्, तदपि स्त्रीलिङ्गे। ह्रस्व उकारान्त तद् भवन्तः चिन्तयन्ति गुरुवत्। अतः सम्यक् तदर्थं किं प्रयोगबाहुल्यदृष्ट्या अस्माभिः शास्त्रमपि अध्येतव्यम्, अथवा प्रकारान्तरेण भिन्नभिन्नटीकाः ग्रन्थाः अपि अध्येतव्यः। तदा एव अस्माकम् अनुवादः सम्यक् भवितुमर्हति। अतः आलस्यम् अनुवादं न उपकरोति। आलस्यं यदि कुर्मः वयं तदा तेन सम्यक् न भवति। केवलं रामः पठति, अत्र संस्कृतत्वम् अस्ति आरम्भिकस्तरे अस्माकं स्तरानुगुणं, मम स्तरानुगुणमपि। किन्तु कालान्तरे यदि इतोपि प्रभावपूर्णं सम्यक् करणीयं चेत् किं कर्तुं शक्यते? रामः एव पठति अस्माकं पार्श्वे, केवलम् अस्ति नै। तर्हि अस्यार्थः अत्र किम्? अस्यार्थः इत्युक्ते वयं वदामः खलु अस्यार्थः एतदस्ति, अथवा अस्यार्थः इत्युक्ते वयमपि अनुवादकार्ये कृतवन्तः स्याम। भवतां वाक्यं नास्ति एतद्, मम वाक्यमपि नास्ति एतद्, किञ्चित् प्रेरणात्मकं वाक्यमस्ति। अतः किं कर्तुं शक्यते? इत्यर्थः अपि कर्तुं शक्यते, अथवा इत्यस्य अर्थः अपि कर्तुं शक्यते। मातृभाषाप्रभावः अपि वारणीयः। मातृभाषाप्रभावः बहु भवति, तदपि शब्दं वयं शब्द ज्ञानाभावात् अथवा अस्माकं पार्श्वे वेकबुलरी नास्ति तर्हि शब्दन्यूनता अस्ति, पदन्यूनता अस्ति चेत् तदापि वयं यं कमपि मातृभाषाशब्दमपि योजयामः। तर्हि एषः प्रभावः अपि संस्कृतात् ततः वारणीयः। रामः कृष्णम् आहूतवान् तेन उक्तं। किं कर्तुं शक्यते? रामः कृष्णम् आहूय अवदत्, उक्तवान्, एतदपि आगच्छति, उक्तवान् अपि सम्यक्, क्लेशः नास्ति। किन्तु एवं कृत्वापि वक्तुं शक्यते। कथं न्यूनं राई का पहाड़ और पहाड़ की राई करणीयं चेत् समास व्यवस्था अस्माकं पार्श्वे और राई का पहाड़ करणीयं चेत् 4 साल की पीएचडी कर लो, एक लघु शीर्षकं स्वीकृत्य 4 वर्षाणि यापयन्तु, 5 लाख या 20 लाख स्कॉलरशिप जीआरएफ द्वारा प्राप्नुवन्तु। कार्यं किम्? एक लघु शीर्षकस्य एवं ग्रन्थः करणीयः, पहाड़ निर्मातव्यं लघु। तर्हि सा व्यवस्था अपि अस्माकं पार्श्वे, सन्धि समास व्यवस्था अस्माकं स्यात्। अतः उत्तराणि लिखन्तु, उत्तराणि वदतु, अथवा उत्तराणि लिखत। किं सम्यक् भवितुमर्हति एतत् सर्वमपि तयमपि शुद्धमस्ति, तथापि किम् अत्र कः दोषः, एवं किं कर्तुं शक्यते इति सा व्यवस्था अस्माभिः चिन्तनीया। यस्मिन् कस्मिन्नपि स्तरे अस्माकं कृते यत् किमपि सम्यक् भवितुमर्हति, कालान्तरेण अस्माकं किं सम्यक् भवेत् इति अनुभवेन अथवा शिष्टग्रन्थानाम् अध्ययनेन, प्रकारान्तरेण विविधग्रन्थानाम् अध्ययनेन च अस्माभिः स्पष्टतया ज्ञातुं शक्यते, अनुभवः प्राप्तुं शक्यते। अग्रे अस्ति कृतवतु प्रत्ययः किम्? यदा कदाचित् आवश्यकता भवति चेत् अभवत्, किन्तु सर्वदा अपि कृतवतु पठितवान् लिखितवान् तदा क्लेशः कः भवति? नरेश महोदय गतदिने वदति स्म कि तस्मिन् लिट् लकारे तो रूपाणि न स्मरन्ति, अथवा लङ् लकारे तो रूपाणि अस्माकं स्मरणे न सन्ति। यदि लकाराभ्यासः न भवति तदा काठिन्यं भवति, सर्वदापि अस्माकं तदेव भवति। तो पठितवान् कृतवान् करोति विभज्य प्रयोग, अस्माकं जुगाड़ व्यवस्था कि गमले में पौधा लगा लो या पानी की बोतल में, बिस्लेरी की बोतल में काट करके उल्टा टांग के पौधा लगा लो। तो फिर ये व्यवस्था, एषा व्यवस्था अस्माकं तादृशी। किन्तु वस्तुतः अस्माभिः गमला एव सम्पादनीयः, तत्रैव पौधारोपणं करणीयम्। अतः पौनःपुन्येन यदा आवश्यकता भवति तदा कृतवतु प्रयोगः कर्तुं शक्यते, किन्तु सर्वदा अपि न भवेत्। अहं 20 वर्षेभ्यः संस्कृतकार्यं कुर्वन् अस्मि, 20 वर्षपूर्वमपि कृतवतु एव आसीत्, और 40 वर्षानन्तरमपि कृतवतु एव भवति। तर्हि आगतः अस्माभिः यद् लक्ष्यम् उद्देश्यं स्वीकृतम् आसीत्, तर्हि संस्कृतात् अथवा सामान्येन सम्भाषणात् वाङ्मयपर्यन्तम् आगता किं वयम्? अतः प्रतिवर्षमपि सा व्यवस्था अपि चिन्तनीया। पश्चात् अस्ति अपठत् न अगच्छत्। अत्र किं करणीयं? पक्षी तो मम हस्ते अस्ति महोदय, भवान् यदि अहं वदति पक्षी मृतः तर्हि अहम् उन्मोचयामि, तो पक्षी जीविता अस्ति, भवता वाक्यं किं भवति? मिथ्या भवति। यदि भवान् मृतः वदति, यदि जीवितः वदति तर्हि अहं तत्रैव मर्दनं करोमि, पक्षी तु अन्तः एव अस्ति। अत्रापि सा व्यवस्था। का व्यवस्था? अपठत् नागच्छत्। न अहं तो अपठत् उक्तवान् आसम्, नागच्छत् न, अहं तो अपठत् न अगच्छत् उक्तवान् आसम्। किं सम्यक् इति, एतदर्थं किं करणीयं? प्राचीनकाले अस्माकं विरामचिह्नप्रयोगः करणीयः। सम्यक् न संस्कृते तो न आसीत्, न दृश्यते, किन्तु आरम्भिककाले अस्माकं पूर्णविरामः एव आसीत्। ब्रेकेट् नासीत्, इन्वर्टेड् कोमा नासीत्, एतत् सर्वं नासीत्। तदानीं कम्प्यूटर् अपि नासीत्। कम्प्यूटर् मध्ये अपि
एषः वर्णः अपठत् इति बोल्ड् कृत्वा अपि दर्शितुं शक्यते, तस्य अभिप्रायः कः? तदेव कोमा मध्ये स्थापनं। यत्र इच्छति तत्र करोतु, किन्तु एतादृशसन्दर्भः यदि आगच्छति तर्हि कुत्रापि तो करणीयः, तदर्थम् उपायः कः? पंक्ति में एवं कृत्वा तो स्थापितुं न शक्यते, अपठत् यहाँ रख दिया, बीच में ये नीचे कर दिया, ये सारी व्यवस्था भवितुं नार्हति। तकनीकी क्षेत्रे अद्य तो लेखन तो समाप्तम्, एतत् टङ्कणम् अस्ति, तत्तो पङ्क्तिशः एव गच्छति। अतः किं करणीयं? कुत्रापि यत् आवश्यकं, यद् सन्दर्भं वक्तुं शक्नोति इच्छति तत्र करोतु, अत्र करोतु। यदि एतत् सन्दर्भे भावं प्रकटयितुम् इच्छति, यदि एतद् भावं प्रकटयितुम् इच्छति चेत् अत्र करोतु, न अतः पूर्वं करोतु या न पश्चात् करोतु। करणीयः तु भविष्यति, तदा एव अभिप्रायः अवगन्तुं शक्यते, अन्यथा एकं लघुवाक्यमपि अवगन्तुम् अस्माकं 5 निमेषाः गच्छन्ति। पुनः मूलग्रन्थः द्रष्टव्यः भवति। अनुवादं कृत्वा तु अस्माकं पार्श्वे कागदानि दत्तानि, मूलं न दत्तम्, इदानीम् अहं किं वा भावं स्वीकुर्याम्? अहं तत्र कोमा योजयामि, न योजयामि चेत् मम अग्रे अपि वै एस् रमेश महोदयः अस्ति, वदिष्यति किं कृतवान् रे, अत्र तो एवं स्पष्टं न भवति, तर्हि ममपि भवति। यदि अहं कोमा करोमि तर्हि भवान् वदति अभिप्रायः तो एवम् आसीत् लेखनस्य। अतः मूलग्रन्थः अपि द्रष्टव्यः, मूलग्रन्थं दृष्ट्वा भावः कः इति आरम्भिकस्तरे एव स्पष्टः करणीयः भावः। अतः विरामचिह्नानां प्रयोगं कर्तुं शक्नुमः वयं। संभाषणसन्देशे इत्यादि इत्यादि संस्कृत सरलसंस्कृतेन लिखितानि पुस्तकानि पश्यामः, तदपि अस्माभिः अवधेयम्। पश्चात् पूर्वं तु तदेव कालान्तरे तदागतं, सः एव सन्दर्भः पूर्वम् उक्तः, सः अवदत् यत् सः जानाति इत्यत्र किं करणीयम्? इत्यत्र अहं न जानामि इति प्रयोगः। सः अवदत्, सः न जानाति, हम लिखते हैं उसने कहा कि वह नहीं जानता है, तो क्या करेंगे अनुवाद? जब उसने कहा तो फिर उसने कहा मतलब आ गया वो, अब उसी का ही कहे ना, जो जिसने जैसा कहा वैसे ही लिखते हैं हम, उसी में और कॉमा लगाते हैं, तो क्या लिखना पड़ेगा? सः उक्तवान् अहं न जानामि। लास्ट में क्या करेंगे? यदा हम ऐसे कोमा और इन्वर्टेड कोमा अल्पविराम अथवा उदाहरणचिह्नानां प्रयोगं कुर्मः, तदा किम् अन्तिमे यत् एतस्य प्रयोगः क्रियते, अन्तिमे किं लेखनीयम्? इति। एवं कृतवान् इति, इति मतलब हो गया उसका वाक्य। ये नहीं कि अब अगले सिस्टम से भी जुड़ गया वो, उसने तो एक ही वाक्य कहा था, हमने सारा जोड़ दिया। जहां जिसने जो पर्टिकुलर स्टेटमेंट दिया वह उतना ही लिख करके हम इति अर्थात उसके भाव को वहीं क्लोज करके अपने विषय को निरंतर आगे बढ़ा सकते हैं। चिह्नं प्रयुज्यते चेत् इति तो योजनीयमेव। यत् प्रयोगापि क्रियते चेत् एवम् उक्तवान् यत्, कथनस्य भावः एवम् अस्ति, कथनस्य आशयः एषः अस्ति, यत् यत् अस्ति चेत् यत् मतलब तब चलेगा क्या 700 पेज तक आगे भी नहीं? जब एक लाइन में खत्म हो जाएगा क्या आशय था, अग्रिमः विषयः तो भविष्यति खलु। अस्माकं पुस्तकम् अनुवादनिमित्तं यत् दत्तम् अस्ति तत्र अस्ति एवं, चाहे धर्म हो चाहे द्वितीयं हो, द्वितीयं 10 पंक्त्याः लिखिता, क्रियापदं न अवगम्यते कुत्र अस्ति, क्रियापदन्वेषणाय अनुवादकार्यदृष्ट्या अस्माकं कृते पुस्तकं यत् दत्तम् अस्ति खलु 1967 अथवा 1963 तमे वर्षे यत् केनापि लिखितम् आसीत्, मोक्षमुद्रेण अस्माकं मोक्षादिना करिष्यते, तर्हि तस्मिन् ग्रन्थे यत् लिखितम् आसीत् तत्र एषा समस्या अस्ति। अत्र वदति ऐसे करना, ये देखिए इस संस्कृति, दूसरे को जानिए, तीसरा चौथा पांचवा, समाप्ति कुत्र अभवत् इति अत्र अभवत् वा तत्र अभवत्, तर्हि 10 पंक्तयः सन्ति तत्रापि बोधः न भवति। अतः एतादृशसन्दर्भे अस्माभिः यत्र समाप्तः भावः समाप्तः भवति तत्र इति प्रयोगः करणीयः। अग्रे अस्माकं शब्दपरिष्कारः आगच्छति। किम् आगच्छति? शब्दपरिष्कारः। एवं रीत्या पूर्वतन उक्ताः ये बिन्दवः सन्ति तान् आधारीकृत्य अस्माभिः स्वस्य अनुवादः सम्यक् करणीयः, अपि च शब्दपरिष्कारदृष्ट्या अपि अस्माभिः करणीयः। अद्यपर्यन्तम् अस्माभिः यत् कृतं प्रतिदिनमपि येन केनापि आचार्येण अत्र किमपि उच्यमानम् अस्ति, क्रमशः वयं तद् व्यवहारे आनयामः। नहीं, मैं जब छोटा सा था तो ऐसे बैठता था टेढ़ा, आप लोगों में से बैठते होंगे तो मेरी पीठ में क्या हुआ, ऐसे आया नहीं था लेकिन हो गया था। आप लोगों में सिर्फ छोटे छोटे, लेकिन फिर किसी ने हाथ रखा पीछे, ऐसे नहीं, ऐसे बैठा कर, जैसे ये हो गया ना ये टेढ़ा, ऐसे ही मेरा भी स्ट्रक्चर टेढ़ा हो गया। तो फिर किसी ने एक दिन कहा ऐसे नहीं, बैठे बैठे कहा ऐसे बैठा करो, सीधा करो, तो सीधा इधर को नहीं इधर को, तो फिर ऐसे बैठा करो। तो मैं भूल जाता मतलब जब जब तो फिर कुछ देर के बाद मेरे को याद आता अकेले बैठे बैठे भी नहीं ऐसे नहीं बैठना, ऐसे ही बैठना। फिर कई बार 1 साल नहीं रहा, 2 साल नहीं, आज अगर वैसे ही बैठता तो कैसे हो जाता आज तक, ऐसे।
अब चम्मच की जरूरत नहीं होती, थाली और मुंह साथ ही होता। लेकिन ये कब आया? अभ्यास से। कथम? अभ्यासेन अनुवाद कार्यमपि एतादृशमेव अभ्यास। अद्य अबोध गड़बड़ चेत् चिंता नास्ति। यदा स्मरणम आगतम शास्त्रम तदेव अहम जानामि तदेव यद, जब वो आवश्यकता के समय कार्य वो ध्यान में आ जाए। ब्रह्मास्त्र को फेंक दिया उसने, किसने? सभी ने फेंका जिन्होंने जरूरत पड़ी। लेकिन किसने वो फेंका? किसने? अश्वत्थामा। हाँ, अश्वत्थामा ने। अब वापिस खींचो, वापिस तो वापिस कैसे खींचो जब किया तो कुछ नहीं, तपस्या तो की नहीं। अर्जुन ने तपस्या की तो उनको सिखाया भी था कि खींच लो, लेकिन तपस्या की नहीं तो फिर तब कहां से खींचो? तब तो जाए जहां जाए। तो इसलिए ऐसा जाए नहीं, जब जब जरूरत पड़े खींचने की तब तक खींच लो। अर्थात अपनी व्यवस्था को वयम परिष्कारं कुर्मः। यदा यदा बोधा भवति हो एवं तो किंतु एतस्य अधिक प्रयोगः न करणीयः तदा तदा तस्य स्थाने विकल्पः चिन्तनीयः। एतादृशं पदम् आगतं चेत् तत्र अवधानं करणीयं, तद्वारणीयं। तदा अस्माकं पंक्ति वयं पश्यामः। अद्य यद् लिखितम् एतद् वयं सुरक्षितं स्थापयामः। एकवर्षानन्तरं वयं गृहं गत्वा पुनः कदाचित् एतत् पुस्तकं नोट्पेड् उद्घाट्य एकवारं पश्यामः अथवा स्वस्य अनुवादकार्यं पश्यामः। अस्माभिः एव स्वयं तत्र परिष्कारः करिष्यते। यदि तस्मिन् एकवर्षानन्तरं पञ्चवर्षानन्तरमपि यत्र परिष्कारः कर्तुं न शक्यते तर्हि वयं चिन्तयामः यत् अस्माभिः पञ्चवर्षेषु किमपि न अवगतम्। यदि पञ्चवर्षानन्तरमपि दिनद्वयानन्तरमपि गतदिवसे कृतस्य अनुवादस्य अनुवादकार्ये वयम् अद्य यदि किमपि परिष्कारं कर्तुं शक्नुमः तदेव आकलनं, तदेव मूल्याङ्कनं यत् अस्माभिः 6 घण्टा अथवा घण्टाद्वय मध्ये किमपि अवगतं, तस्मिन् सत्रे किमपि अधिगतम्। अतः मूल्याङ्कन दृष्ट्या अस्माकं सन्दर्भे एतादृशी व्यवस्था अस्ति। अतः शब्दपरिष्कार दृष्ट्या पूर्वमेव अस्माभिः चिन्तितम् अथवा तत्कृतं। तत्सन्दर्भे एव केचन शब्दाः अत्र प्रतीयते। देखो किं कृतम् अनुवाद सन्दर्भे? विभावरे यावन्ति कृष्णा भवेत्। कः अभिप्रायः? भवतां कृतमेव कार्यमेतत्। हाँ, रात्रि तरी अस्ति। हिंदी में तो है राम जाता है, 15 अगस्त होते हैं, झंडा फहरता है, सब लोग लड्डू खाते हैं और घर को जाते हैं, या जाता है या खाता है या पीता है। तत्र तो है संदर्भे समस्या नास्ति। अत्र तो यदि अस्ति एक बारं प्रयुक्तं, द्वितीय बारम् अस्ति प्रयुक्तं चेत् मम रेपुटेशन न्यूनं भवति। अरे है पुनः पुनः अस्ति अस्ति किं लिखितम् एतत्? एतते वदतु, वर्धते वदतु, इतोपि वर्तते किमपि योजित्वा 22 उपसर्गाणां योजनं करोतु, वर्तते पुनः पुनः लिखतु, अस्ति अपि। परन्तु सा समस्या अस्माकं नहीं। समाजः अन्यः चिन्तयेत् न चिन्तयेत्, अहं चिन्तयामि अतः अहं न लिखामि। मम स्वाभिमान निमित्तम् अहम् एवं करोमि, किन्तु तेषां 97% जनानां सन्दर्भे अहं न चिन्तयामि। अतः विभावरी रात्रिनिमित्तं विभावरी कस्मिन् राज्ये प्रवर्तते अथवा कस्मिन् राज्ये प्रसिद्ध शब्दः अस्ति? भारतस्य कति राज्यानि सन्ति? 10? 8 सन्ति? 28। तर्हि 28 राज्येषु विभावरी कुत्र भवति? विभारे प्रयोगः न भवति। भवति रात दिन और किं? यदि पृच्छामः गद्दिने यथा पृष्टं किम् आसीत् तर्हि अद्यापि पृच्छामः कुत्र भवति? भवतां कृते रात्रिनिमित्तं भवतः भाषायां कः शब्दः, भवतः भाषायां कः शब्दः? तो फिर यः अस्ति सः तस्य चयनं। किन्तु किमर्थं कृतम्? अहमपि विद्वान् अस्मि। विभावरी अहं पठितवान्, अमरकोशम् अहं पठितवान् चेत् अन्येषां कृते किमर्थं समस्यां करोति? स्वस्य ज्ञानं स्वपार्श्वे स्थापयतु। अहं तु आचार्य कृत्वा गतवान्। यदा नियुक्तिः प्राक्शास्त्रीकक्षायां पाठनीयम्, इदानीम् आचार्य ज्ञानमपि तत्र स्थापयामि, तदा मम सन्तुष्टिः न भवति। स्वस्य सन्तुष्टिनिमित्तं सर्वमपि तत्र क्षिपामि। भार रहित शिक्षा NCF 2005 की बिना भार किताबों का नहीं होता। यदा वयं विद्यालये पठामः स्म तदा 15 किलो का बैग भवति। हिस्ट्री अपि पुस्तकम् आवश्यकम् और भूगोल अपि आवश्यकं, राजनीतिक विज्ञान अपि त्रयमपि नेतव्यं। किमर्थम्? अध्यापकः किं करोति? 10 मिनट राजनीतिक इतिहासं पाठयति, 10 मिनट भूगोल पाठयति और 10 मिनट राजनीतिशास्त्रं पाठयति। किमर्थम्? इतिहासे 300 पृष्ठानि सन्ति पुस्तके। 300 पृष्ठानि पाठनीयानि चेत् वर्षमपि न्यूनं भवति। कथं पाठनीयम्? एवमेव पाठनीयम्। अतः त्रयमपि विषयः 30 मिनट में पाठनीय। पुनः टिप्पणी पुस्तिका अपि द्रष्टव्या। तर्हि 1 कॉपी और 3 पुस्तकें। इतिहास निमित्तं 4 किलो वजन नेतव्यं भवति। तदा स्यूतः शहीद भवति एकस्मिन् मासे। 15 दिन में यहाँ से फट जाता था बैग, और कमीज भी फट जाता, उसकी चमड़ी नहीं फटती थी, बाकी सब कुछ फट जाता था। क्यों?
वो भार शिक्षा थी, एक वो भार और एक ये भार विभावरी का भार, द्वयमपि समानम। शब्दानादिगम्यते चेत भाराय भवति, किम लिखितम अन्वयः कः कुत्र क्रियापदम कुतः अर्थः स्वीकरणीयः, द्वयमपि समानम। अतः एक टेंशन ददातु, किंचित् कोपेन वदतु, दिनद्वयं निद्रा नागच्छति, 5 वर्षानन्तरं शुगर् अपि भवति। तो एषः अपि भाराकर्षण, भारकथनेन अभिप्रायः मजदूर यः उत्थापयति सः भारः न, मानसिक भारः अपि वैचारिक भारः अपि। अतः किं करणीयमासीत्, रात्रि यावती गृह्णा भवेत्। द्वितीयं दिनकरतेजः, किमस्ति, कः अभिप्रायः एतस्य, अनुवादः कः भवेत्? सूर्यतापः वाले केचन सन्ति, केचन सूर्यप्रकाशः। करणीयं किमासीत्, समासः अनावश्यक स्थाने अथवा समासनिमित्तम् आदरः आरम्भिकस्तरे न। किं करणीयं तर्हि? इदानीं यः तो जानाति विग्रहं सः तो करोति सूर्यस्य, केचन एवमपि सूर्याय प्रकाशः, तर्हि अहमेव करोमि टॉर्च द्वारा, भवतः चकासा भवेत्। यदि समास अथवा विग्रह शैली अथवा एतद् अधिगतम् अस्माकं नास्ति तर्हि कथं किं सूर्यस्य प्रकाशः सूर्याय प्रकाशः तदपि भवति। सूर्यं विभक्ति तो 6-7 अपि भवन्ति, किमपि योजयामि चेत् तस्य प्रकाशः, तर्हि तदपि गच्छेत्। अतः किं करणीयं तर्हि, सूर्यस्य प्रकाशः सरलरूपेण दिनकरकः वयं जानीमः, अथवा यस्मिन् राज्ये दिनकर इति प्रसिद्धः ते जानन्ति, किन्तु सर्वे तो न जानन्ति दिनकर। अतः दिनकर निमित्तं यस्य पदस्य चयनं करणीयं तदपि करणीयं। तेजः इति, आज सूर्य का तेज हो रहा है, हमको क्या चाहिए, प्रकाश, तेज थोड़ी चाहिए हमको, हमको दूध थोड़ी उबालना है, हमको तो कमरे में अंदर रखा क्या है संवादशाला कक्ष में या डायरेक्टर कक्ष में वो देखना है। उसको तेज से थोड़ी देखेंगे कि हाँ जितना गर्म हो जाएगा उतना अंदर दिखेगा, अंदर से तेज से नहीं दिखेगा, दिखेगा किससे, प्रकाश से दिखेगा। तो यस्मिन् संदर्भे एकः अपि शब्दः, सर्वे अपि शब्दः सर्वार्थकाः न, अर्थात् तेषां पृथक् पृथक् अर्थः। कश्चनपि शब्दः कस्मिन्नपि ग्रन्थे पर्याय रूपेण नास्ति। हम बोलते हैं कि पर्यायवाची है, पर पर्यायवाची नहीं है। हम कहते हैं ना कि हे बिखेर देती वसुंधरा मोती उसके आने पर, तो कौन बिखेरेगा? मैं ये भी तो बोल सकता हूँ कि हे बिखेर देती धरती मोती उसके आने पर, तो क्या बिखर जाएगा? वसुंधरा क्या क्या मतलब होता है? वसुंधरा पृथ्वी, वसुंधरा का मतलब क्या होता है? हाँ, तो जो रत्न को धारण करेगी वही बिखेरेगी। धरती का क्या मतलब होता है? रतन। भूमि धरा पृथ्वी सर्वेषां भिन्न, कदाचित् पार्थ वदति, कदाचित् गुडाकेशः वदति, तदा किम् अर्जुनः गुडाकेशः अपि अर्जुन, तस्य विशेषणं सः तस्मिन् कार्ये दक्षतां सम्पाद्य तद् अर्जितवान्, सामर्थ्यम् अर्जितवान्, तदा गुडाकेशः। किन्तु गुडाकेशः अर्जुनः इति सः, तर्हि पर्यायपदं न, विवेकः सामर्थ्यं सम्यक्। यदि लेखकः अभिप्राय विशेषात् दिनकरतेज इति पदं प्रयुक्तवान्, तदानीमपि सूर्यस्य प्रकाशः एव अनुवादकेन लेखनीयः। नहीं, एतादृशम् अत्र न भवेत् उद्वेलनं। लिखितवान् अहं, भवान् लिखितवान् अहं किं कर्तुं शक्नोमि, किन्तु किं लेखनीयं, कस्मिन् सन्दर्भे लेखनीयं तत् सः प्रयोगं कृतवान् सम्यक्। तस्य छन्दोबद्ध रचना काचिदस्ति, तत्र निबन्धः अस्ति, पदत्रयात्मकं वर्णत्रयात्मकं पदम् आवश्यकं, चतुष्टयं न भवितुमर्हति। अतः तेन यः प्रयोगः कृतः तथापि तत्र पदद्वयमेव नास्ति, अन्यानि अपि पदानि सन्ति, यथा धरती भूमि धरा पृथ्वी एतत् सर्वमस्ति। वसुन्धरा कस्य कुत्र प्रयोगः, वसुन्धरा तत्र वसु इति पदे सामर्थ्यम् अस्ति, अतः तत्र एवं वदति पङ्क्तिं। तो कवि कियान् बुद्धिमान् स्यात्, तो काव्यम् एव न भवति। मम काव्यं मध्ये लिखामि चेत् काव्यं न भवति, तत् कथा भवति। 50 वर्षानन्तरं लिखामि तदा 500 शब्द का कवि, मेरी आज की कविता जब कल 50 शब्द में बदल जाएगी तब होगी वो काव्य। आज तो वह क्या है, आज तो जो मेरे मन में आ रहा है वो सब लिख रहा हूं, वो सब नहीं। अतः दिनकर तेज सूर्यस्य प्रकाशः अनुवाद संदर्भे। नदी न पिबति स्वापः, एतस्य किं भवेत्? नदी पद्य प्रयोगः कृतः अस्ति, किन्तु तदेव तस्यापि अपेक्षा कठिनं वक्तव्यं। तद् विद्यालयेषु पाठयामः, विद्यालये अस्ति पाठ्यक्रमे नदी न पिबति स्वापः। तर्हि तेषां कृते किं कथनीयम्? आप अपने लिए आपः की किसको बोलती, किं वदति? अतः नदी पिबति स्वस्य, नदी न पिबति स्वस्य जलम् अथवा स्वजलम्। अत्र किं कर्तुम्, एतादृशसन्दर्भे अग्रे स्वजलम् अथवा स्वस्य जलं, तथापि सरलमानकदृष्ट्या वयं लघु खण्डशः प्रतिखण्डमपि प्रतिपदमपि पृथक् लिखामः, तदा सौकर्यम्। अग्रे नास्ति वृक्षः स्वफलानि,
एवं तो तत्रापि न लिखितं स्यात् तर्हि सरलकरणीयः ग्रन्थः यदनुवादकार्यनिमित्तम् अस्माकं कृते वाक्यं दत्तम् आसीत् किन्तु अस्माभिः तत् कठिनं कृतं कि वहां लिखा होगा कि वृक्ष अपने फल स्वयं नहीं खाता है, तो हमने क्या किया अनुवाद, नास्ति वृक्षा फलानि। अब तद सरलम् आसीत् अथवा एतत् सरलम् आसीत् तर्हि न खादति वृक्षा स्वफलानि अथवा वृक्षः स्वफलानि न खादति। अतः दार्शनिक और आध्यात्मिक वाक्य ये क्या है, ये तो एवमेव लिखितम् अत्र संस्कृतम् एवमेव अनुवादकार्ये अपि तत्र योजितं दार्शनिकम् आध्यात्मिकं च वाक्यम् अनुवादः तस्य एवं करणीयः। अग्रे सहनशीलता तथा धैर्यं भवति। तो अभिप्राय क्या है, सहनशीलता और धैर्य होता है, पर अब अस्ति किं तत् सहनशीलता तथा च धैर्यं भवति अथवा सहनशीलता धैर्यं च भवति। नहीं तो यथा राजा तथा प्रजा शठे शाठ्यम समाचरेत, जैसे को तैसा, ये है पीछे वाला सहनशीलता को धैर्य। तो जैसी सहनशीलता वैसा धैर्य, किंतु अभिप्रायः किम एषः एव तत्र कथनस्य। अतः बृहत्तमं तो कश्चन दोषः एक प्रकार वयं संस्कृतज्ञाः दानिनः अस्माकं पार्श्वे बहु धनं भवति, अतः वयं वर्णमपि एकं पदमपि वर्णम् अतिरिक्तमस्ति चेत् स्वीकरोतु अस्माकं, एवम् अस्माकं झोली मध्ये बहु अस्ति। अतः तत्र एक अतिरिक्तः अनवधानेन आगतं प्रमादवशात् वा आगतं तत् सः भिन्नः। पश्चात् अर्जुनं दत्तम् उपदेशः। इदानीं किं भवेत्, अर्जुनं दृष्टम्। अन्तिमे यः महोदय लिखति किं नाम वाक्यं लिखति, अर्जुनं दत्तम् उपदेशः किं भवेत् अत्र, वदतु अन्तिमे भगिनी वदतु। एतस्य वाक्यस्य किं शुद्धं रूपं भवितुमर्हति, अत्र तु किञ्चित् चिह्नमस्ति खलु, त्रिशूलं दृष्ट्वा साधोः अवबोधः भवितुमर्हति अथवा साधुं दृष्ट्वा त्रिशूल अपि साधोः हस्ते आसीत् इति अपि बोधः भवितुं, लिङ्गलिङ्गी। हा, तदा किं भवेत् वाक्यस्य अनुवादः, दत्तो दत्ता ये ओ कथम् आगतं, ये किमर्थम् आगतम्, एतत् आरम्भिकस्तरे न करणीयं। वैयाकरणानाम् एषः क्लेशः भवति, तेषां कृते पाठनमेव तादृशं भवति, किन्तु दत्तोपदेशः दत्तः उपदेशः अपि शुद्धमेव स्यात्, दत्तो एव करणीयं, तदा तो लोकव्यवहारः सम्यक्। अतः अर्जुनाय किमर्थं, सम्यक् धन्यवादः, अर्जुनाय दत्तं दा धातुः अस्ति खलु, कारकाणाम् उपयोगः तत्रैव, किमपि पदं दृष्ट्वा किं प्रयोक्तव्यमिति अर्जुनाय दत्तः उपदेशः। अग्रे प्राप्त्यर्थे कुञ्जी, प्राप्त्यर्थे कुञ्जी, प्राप्त्यर्थे कुञ्चिका टीका व्याख्या, कुञ्जी किं स्यादिति, अतः प्राप्त्यर्थे त अपि यत्र तकार अपि पूर्ण अस्ति, प्राप्त्यर्थे कुञ्चिका टीका व्याख्या वा। अन्तर्मनस्य सन्तुलनात्, एतस्य किं भवेत् शुद्धम्, अन्तर्मनसः, तत्र किमपि वाक्यं लिखितमासीत्, ततः एकं पदं चितं, किं किं दृष्ट्या चितं चेत् सन्दर्भः तु ज्ञातव्यः, किन्तु लिखितम् एवम् आसीत्। अतः प्राप्त्यर्थे प्राप्त्यर्थम् एवं लेखनीयं, तया दृष्ट्या लिखितम्। प्राप्त्यर्थम् इति अनुवादः किम् अव्ययपदं भवति, तदा प्राप्त्यर्थं करणीयम् अर्थप्रयोगेन, तद् कदाचित् भवितुमर्हति, तद् भवन्तः प्रमाणं। तथापि सन्देहः अस्ति चेत् लेखनीयं स्वस्य पार्श्वे, स्वस्य पुस्तकं दृष्ट्वा अन्यान् न प्रष्टव्यं, वयं स्वयं गत्वा कोशं पश्यामः, किं शुद्धं भवेत् तत् परिष्करणीयम्। अहमपि ब्रह्मा नास्मि, मत्ता उपरि अपि अनेके ब्रह्माः सन्ति, सम्यक्। अस्माकं संस्कृतिः सा एव, किमपि संसारे ये सन्ति तत्र तो तलवार स्वीकृत्य अद्य एव समाधानं कर्तुं शक्यते, किन्तु यदि ब्रह्मा विष्णु और महेश अपि अस्माकं वत् अनूप पाण्डे महोदयस्य स्थाने शिवजी उपविशति, तर्हि मनुष्यस्य सामर्थ्यं तु तादृशं कि भवता एव समाधानं पूर्वं करोमि, तर्हि शिवेनपि युद्धं कर्तुं वयम् उद्यताः। किमर्थम्, आत्मनः न्यूनतां गोपयितुं, तत्रापि वयं तस्यापि शिरसि भवामः ईश्वरस्य। अतः ईश्वरः न दृश्यन्ते, देवाः प्रकटिताः न भवन्ति, नो चेत् किमर्थं मम पुत्रः अद्य सहसा मृतः, अहं तो प्रतिदिनं भवतः कृते जलम् अर्पयामि, तदा शिव अभिषेकं करोमि, भगवान मम उपकारं न करोति, तर्हि अद्य बंदूक में 4 गोली संस्थाप्य और शिव के आर पार कुर्मः।
पश्यामः भवान् किं करोति भवितुं शक्नोति कोप स्थितिः यदा भवति तदा आत्मीय कश्चन आत्मीयस्य वियोगः भवति चेत् किमपि कर्तुं शक्यते। अतः अस्माकं सनातन संस्कृतौ तत् सर्वमस्ति। ददातु कियदपि ददातु, सः शृणोति वा न शृणोति, किन्तु आत्मनः तुष्टिं करोतु, स्वस्य बीपी ब्लड प्रेशर एतत् स्थिरं करोतु, सामान्य अवस्थां प्राप्नोतु। अतः ब्रह्मा कुत्र अस्ति इति अस्माकं तया दृष्ट्या साधनं करोतु। अतः अंतर्मनसः संतुलनात् शांति अस्माभिः एवं न लेखनीयम्। आगतः बहुधा विषयः। सस्रः दीपः अत्र बहुनां भवति त्र लिखन्ति, किन्तु अत्र तो एवं फॉन्ट माध्यमेन आगतं, तत्र तो साक्षात् एवमेव लिखितम्, एवम् और एवं सहस्रं हरि सहस्रं दीपः तदेव लिखितं, किन्तु लिखितम् एवम् आसीत्। तत्र तो फॉन्ट दृष्ट्या अत्र आगतम्। अत्र भ्रमः भवति कदाचित्, एक स्थापयामि वा द्वयं स्थापयामि एक प्रातःकाले अपि न दत्तवान् आसम् एकस्मिन् पदे। अतः अत्र ददामि तस्य अपि भवेत् पूर्ति, और ले जाइए थोड़ा कि वो कहते हैं ना लास्ट में हम पत्रम पुष्पम फलम तोयम, और कोई भी दान दंड भी जो भी रह गया हो, गलती फलती जो हो गई, उसके लिए भी 10 रुपए और चढ़ा दो। तो लो अभी एक और पकड़ लो, र हमारी र है कि त्र है, ये तो वही जाने गुरुजी, अपने तो दिख दिया। तो सह भावना एकः ज्ञानवान एवं लिखितम्। अतः एकः ज्ञानवान किं रूपं भवति इति अस्माभिः अधिगन्तव्यं। शत्रुः क्रोधं तथा अहंकारं भवति। किं भवति? शत्रुः क्रोधः अहंकारः च भवति, अथवा तथा च अहंकारः भवति। तो वो शैली हमको दूर करके आरंभिक स्तरे एवं रीत्या विलिख्य पश्चात् परिष्कारः करणीयः। अधुना धर्म नाम्नः पूजा पद्धति नास्ति। किं भवेत्? धर्मस्य नाम्नः पूजा पद्धति नास्ति। ऐसे या धर्म नाम्नः पूजा पद्धति कथं क्रियते चेत् एतदस्ति पद्धति लिखितं। किं? द पूर्वं लिखितं, तदनन्तरं द। अत्र लेखने काचित् विकृतिः, अतः तत्परिष्करणीयं। वयं सन्तुष्टं भवति, अत्र तो सामान्य दोषः, किन्तु अस्मासु सन्ति एतादृशापि। तो सर्वेषामपि पृष्ठभूमि समानस्तरीया न भवति, तेषां दोषः नास्ति, अस्माकमेव दोषः अस्ति। वयम् अस्माकं पद्धतौ किमस्ति, यथा अहं 6 to 8 अध्यापकः, कश्चन प्रैमरी मध्ये अध्यापकः या 6 to 8 पश्यति, सः एवमेव वदति कि तत्र न पाठयन्ति, प्राथमिकस्तरे छात्राः एतादृशाः आगच्छन्ति। एवं कृत्वा एव वर्षत्रयं यापयति, 6 to 8 गच्छति, 9मी कक्षायां पुनः प्रविशति। पूर्वं प्रैमरी मध्ये पठितवान्, कः पाठितवान् एतत् प्रष्टुं वयं साक्षात् आरोपयामः, किन्तु वयं किं कर्तुं शक्नुमः तत्स्थितौ तद् कर्तुम् अस्माभिः प्रयासः करणीयः। नहीं तो फिर एकस्मिन् राज्ये कांग्रेस सर्वकारः, अपरस्मिन् राज्ये बीजेपी सर्वकारः, केंद्रे बीजेपी हमको करने नहीं दे रही है, दिल्ली में कुछ करने नहीं दे रही है, ऐसे 5 साल गवा दिए और 15 साल गवा दिए। फिर आरोप समाज को संतुष्ट कर्तुम् एतादृशं वाक्यं। अतः वयं सन्तुष्टाः भवामः इति वयम् आधारेण भवामः इति प्रयोगः उत्तम पुरुष बहुवचन से। ज्ञानवानः सज्जनः, ठीक है, बिंदी लगन्तम् और संस्कृतं बनन्तम्। तो फिर ज्ञानवान सज्जनः रूपं शुद्धं किं भवति? ऐतिहासिक सांस्कृतिक च वाक्यानि, ऐतिहासिकानि सांस्कृतिकानि च वाक्यानि। पश्चात् गुरुकुलीय प्रणाली सम्यक् अस्ति। गुरुकुलीय, परन्तु गुरुकुलम् अत्रापि एवमेव भवति, दीर्घ लघु लघुपि चिन्तनीयं किं भवति शुद्धं किं, तत्सर्वं शास्त्रं दृष्ट्वा अथवा शिष्टप्रयोगाय अध्ययनं करणीयं। भवान् वदतु महोदय वाक्यम् अत्र किं भवेत् अनुवादः। एतत् सर्वं पृष्ट्वा क्रियते चेत् तावदेव तिष्ठति अस्माकं ज्ञानं, किन्तु शब्दकोशं दृष्ट्वा क्रियते चेत् न जाने यत् पदम् अहम् अन्वेष्टुम् इच्छामि, यदर्थं मम कृते पदम् आवश्यकं, तस्य अपेक्षया पूर्वमेव एकं पदम् एतादृशम् आगतम्, ओहो एतदपि पठितुं योग्यम्, अतः रुचिः अभवत्। इदानीं पदं दृष्ट्वा अहं कार्यं चालयामि, कालान्तरे एवं रुचिः अत्र भवति, मतिः भवति, अहम् एकवारं तत् पश्यामि, तत् सम्यक् आसीत्, तत्र किमपि बहु सम्यक् लिखितम् आसीत्, सः शब्दकोशः मम कृते आवश्यकः। अतः शब्दकोशः एतदर्थं द्रष्टव्यः। अन्येषां पुरतः भवान् वदतु महोदय एकं पदं, भवान् एकं वदतु, एवं वदतु, एवं एषा शैली अस्माकं सुदूरपर्यन्तं न नयति। अतः अनेकानां भाषाणां किं भविष्यति? वक्तुं शक्नोति कश्चन? सम्यक् अस्ति। तर्हि किं भवति? अनेक इति सर्वनाम शब्दः, अतः अनेकासाम्, अनेकेषाम्, अनेकासां भाषाणां। तो मान्यतानां तो नकारः, पश्चात् मान्यतानां, यत्र कुत्रापि न आदि यत्रापि न, तस्यापि कश्चन नियमः, सः अपि अस्माभिः तद् द्रष्टव्यं। तथाश्च
एकः एकं ब्रह्मास्त्रम् अत्र क्षिप्तं सम्यक् अस्ति नैति तर्हि यतोहि विसर्गः अत्र सकारः नास्ति पयस्वत् शब्दः न भवति पदं न भवतः तथा च पृथक् करणीयं सः अभिप्रायः व्यावहारिक संवादात्मक वाक्यं च ये भी सोचते हैं कि चंद्रबिंदी चलो एक जगह भारत एक जगह पाकिस्तान लगा दिया तो फिर ये किंतु कुत्र भारतम और कुत्र पाकिस्तान सः अभिप्रायः अस्माभिः अवगन्तव्यः पाकिस्तानस्य स्थानं पाकिस्तान तत् सन्दर्भे अस्ति पर्टिकुलर क्षेत्रं तो फिर एतत् सर्वमपि समुचित स्थाने प्रयोक्तव्यं व्यावहारिकं संवादात्मकं च वाक्यं संवादात्मकं वाक्यं च अथवा पुंलिंग और पुंलिंग लेखन संदर्भे कुत्र अनुस्वारः कुत्र अनुनासिकं सहजतया पतनः भवति पतनः मतलब सहजतया पतनं भवति इति अभिप्रायः महान रिपुः तो महान जितना बड़ा शब्द उतना हटाओ वाले को उसको भी पूरा कर दो तो काम भी बड़ा और नाम भी बड़ा इसलिए न महान रिपुः अत्रापि किन्तु लेखितुं लिख्यते तो एवं हलन्त महान महान्तो महान्ता दृष्टिकोणः गतदिनेपि गतविगतदिनेपि अस्माभिः श्रुतं दृष्टिकोणः वस्तुतः किं दृष्टिकोण एतदेव श्रूयते हिंदी भाषायापि अतः अस्ति किं दृष्टिः दृष्टिकोण इति पदम् अथवा इत्यस्य पदस्य अभिव्यक्तिं दृष्टि पदमेव अभिव्यञ्जति संस्कृते क्रमांक 5 एवं लिखितं क्रमांकः 5 अर्थात् विसर्गः अपि योजनीयः एतत् सर्वमपि न योजितं चेत् तेन किं किन्तु संस्कृतत्वं न भवति सम्यक् पश्चात् शोधार्थी महिला अस्ति महिला किन्तु लिखितं किं शोधार्थी आपका विधेय शोधार्थी आपकी विधेय अथवा विधेया शोधार्थी भवेत् किं शोधार्थिनी सम्यक् किन्तु अस्माकं पत्रं कदाचित् तस्मिन् समये कश्चन परिष्कृत्य अस्माकं प्रार्थनापत्रम् अवकाशं तो ददाति किन्तु अस्माकं प्रार्थनापत्रे अंडरलाइन करोति चेत् लज्जा भवति खलु अस्माकं केचन तादृशा भी भवन्ति पढ़ात् कहाँ से आए कौन सा डिपार्टमेंट में हो तत्र पाठयन्ति न किमपि कः अस्ति अध्यापकः तो अस्माकं कारणात् तस्य अपि कजा आगता तस्य अपि आगता क्रमः यत् तमेव आह्वयतु प्रार्थनापत्र अस्माकं कारणात् अन्यस्यपि गौरवतः अवधानं करणीयं शोधार्थिनी पश्चात् वाक्यपरिष्कारः अपि शब्दपरिष्कारः अस्माकम् आसीत् अस्माकं वाक्यमपि भवति चेत् पदसमूहः वाक्यं तस्मिन् सन्दर्भे अपि अस्माकं किम् अस्ति वाक्यमपि परिष्कुर्मः वयं वाक्यं परिष्कुर्मः अर्थात् वाक्येषु अपि शब्दपरिष्काराय पदानि संस्कृत भाषा केवलं देववाणी न अपि तु विज्ञानं गणितं खगोलशास्त्रं च तत्रापि अस्ति खगोलशास्त्रं तत्र सम्यक् शास्त्रं तथा च दर्शनस्य आधारशिलामपि अस्ति सम्यक् अस्ति वाक्यं किं भवितुम् अर्हति कश्चन वदतु एकः गौरवः आधारशिला तत्रापि एकः दोषः अस्ति आधारशिला द्वितीयः देववाणी अत्र द्वितीयः तृतीयः केवला केवला देववाणी न अपि तु अस्ति किमपि आधारशिला सम्यक् केवला किन्तु अत्रापि सम्यक् अस्ति योजनं तु करणीयं योजनं कथं कर्तुं शक्यते यदा फेविक्विक् भविष्यति तदा एव भवितुं शक्नोति अतः संस्कृत भाषा केवलं देववाणी न केवलमिति केवला अव्ययम् अकेवलम् एवम् उपयुज्यते चेत् देववाणी न अपि तु विज्ञानस्य गणितस्य खगोलशास्त्रस्य दर्शनशास्त्रस्य च आधारशिला अपि अस्ति आद्योपान्तं द्रष्टव्यम् अन्तिमे यदा क्रियापदं प्रयोक्तव्यं तदा मम तद सः संदर्भः ज्ञातव्यः किं ये कि ऐसे नहीं बैठना है ऐसे बैठना है तो फिर एषः संदर्भः सर्वदा अपि अग्रिमं पदं किम् अस्ति इति पूर्वतनपदे विचारः करणीयः साहित्यिकं काव्यात्मकं च वाक्यानि सम्यक् अस्ति किं भवेत् सम्यक् साहित्यं साहित्यिकं काव्यात्मकं च वाक्यम् और यदि वाक्यानि दृष्ट्वा समाधानं करणीयं चेत् साहित्यिकानि काव्यात्मकानि च वाक्यानि एवम् अग्रे सत्ये अहिंसा करुणा मार्गे चालयितुम् एका किं करणीयं किं कर्तुं शक्यते योजकचिह्नं नापि स्थापनीयं चेत् तो सत्यस्य अहिंसायाः
करुणायाः अत्रापि दोषः अहिंसायाः विसर्गः करुणायाः च मार्गे चालयितुम् एतादृशं तु एवं कश्चन संस्कृतत्वम् अस्माभिः सम्पादनीयं स्वकार्ये अनुवादकार्ये अथवा सम्भाषणे अपि क्रमशः अस्माभिः स्वस्य स्तरवर्धनं करणीयम् अपि च शब्दपरिष्कारः अस्माकम् अवश्यं वाक्यपरिष्कारः च अस्माभिः अवश्यं करणीयः सम्यक् एतावत् उक्त्वा धन्यवादः भवद्भ्यः महाशिवरात्रिपर्वणः शुभकामनाः अग्रिमं सत्रं प्रायः गणेशः अस्ति तथापि महोदय आगच्छति सम्यक् अत्र योजक चिह्नस्य इत्युक्ते शास्त्रे तथा व्यवस्था नास्ति अतः योजकचिह्नं न यथा योजनीयं भवति तत्र कृतं तथैव समीचीनं वा एतदः कृतं समाप्तं चिह्नस्य आवश्यकता हाँ, तर्हि अग्रे अस्माकं प्रायोगिककक्षा अस्ति